व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदे ऋंशुभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम इति आमुखपटले संबद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। अधुना षदेशितः इति सूत्रस्य भाष्यस्य व्याख्यानं प्रचलति। पूर्वदिने आगतं कृतेपि अटि प्राप्नोति अकृते प्राप्नोति नित्यत्वात् लादेशस्य आत्मनेपद एव अडागमो भविष्यति। अर्थात यत् अडागमः लादेशे कृते प्राप्नोति अकृते प्राप्नोति। फलतः अत्र तत्र लादेशोऽपि नित्यः एवं अट अविनित्यं पूर्वम् इत्थमासीत् परत्वात् अडागमः नित्यत्वात् लादेशः कृतेपि अटि प्राप्नोति कृते प्राप्नोति नित्यत्वात् लादेशस्य आत्मनेपदे पद एव पूर्वं भविष्यति अनन्तरम् अडागमः भविष्यति एवं रूपेण विचारः सञ्जातः। अत्र वार्तिकमस्ति नित्यत्वात् लादेशस्य आत्मनेपदे अडागमे इति चेत् अटः नित्यत्वात् आत्मनेपदाभावः तस्मात् उपसंख्यानम् इति वार्तिकमस्ति। किं तात्पर्यम् एतस्य वार्तिकस्य? नित्यत्वात् लादेशस्य आत्मनेपदे अर्थात यदा लादेशः नित्यः तर्हि तस्य लादेशस्य आत्मनेपदे सति अनन्तरम् अडागमः इति उक्तमस्ति। चेत् अटः नित्यं तर्हि अटः नित्यनिमित्तत्वात् आत्मनेपदाभावः इति अतः आत्मनेपदस्य उपसंख्यानमत्र करणीयम्। एतस्य मुख्यं तात्पर्यं किमस्ति इत्युच्यते नित्यत्वात् लादेशस्य आत्मनेपदे अडागमः इति एवम् उच्यते चेत् अडपि नित्यनिमित्तः नित्यनिमित्तः इत्यस्य नित्यं निमित्तं यस्य स इति नित्यनिमित्तः अडपि नित्यनिमित्तः कृतेपि लादेशे प्राप्नोति अकृते प्राप्नोति। अधुना किमस्ति अट नित्यनिमित्तत्वात् आत्मनेपदस्य अभावः एतस्य किं तात्पर्यम्? अर्थात यदा अत्र कश्चन धातुः वर्तते यस्य विषये पूर्वं समागतः विचारः यथा न्यविशत् व्यक्रीणीत इत्यादि। न्यविशत् अत्र निर्विशः इति सूत्रमस्ति। स निपूर्वक विषधातोः अत्र आत्मनेपदं विदधाति लादेश लकारस्य स्थाने आत्मनेपदस्य नियमनं विदधाति। तत्रैव अयं प्रसङ्गः उत्सर्गपूर्व विषय नियमे अडव्यवाय उपसंख्यानम् इति वार्तिकमागतं तस्य व्याख्यानं चलति साम्प्रतम्। अतः यदा अत्र यथा विषधातुः लङ्लकारः विषल इत्यवस्थायाम् अत्र नि इति उपसर्गोऽपि प्राप्नोति भवत्येव अत्र अडागमस्य प्राप्तिः भवति।
यदा अडागमः स्यात् सौ अडागमोपनित्या लादेशोऽपि नित्यः। यदा अडागमः क्रियते अडागमस्य अनन्तरमत्र विकरणं भवति, विकरणस्य व्यवधानात् तत्र लादेशः न स्युः इति विचारः। अतएव उच्यते अटो नित्यनिमित्तत्वात् आत्मनेपदस्य अभावः। कथम् आत्मनेपदस्य अभावः? मध्ये विकरणस्य सत्त्वात्। तस्मात् संख्यानम् अर्थात तस्मात् संख्यानं कर्तव्यम्। अर्थात पुनः एतस्य विषये कश्चित् नियमः आश्रयः इति तात्पर्यम्। एतस्य व्याख्यानं भाष्यस्य कैयटः अपि विदधाति। कृतेऽपि लादेशे स्थानिवद्भावात् लुङ्गादि विपदेशः अस्ति इति प्रदर्शनार्थं निमित्तग्रहणम् उपात्तम्। नित्य निमित्तत्वात् इत्यत्र कृतेऽपि लादेशे, लादेशः जाता है, तो लादेश स्थानिवद्भावात् लुङ्गादि व्यपदेशो अस्ति। स्थानिवद् तत्र तत्र यदा स्थानिवद् भावः क्रियते, यतो हि लकारस्य स्थाने लुङ्गः स्थाने लङः स्थाने एव आत्मनेपदानां तत्र विचारः स्यात्। तत्र स्थानिवद् भावः चेत् क्रियते तर्हि लङ् स्वरूपं स्यात्, लुङ् स्वरूपं स्यात्। तस्याम् अवस्थायां प्रदर्शनार्थं निमित्तग्रहणम् उक्तं वर्तते इति नित्यनिमित्तत्वात् इत्यस्य तात्पर्यम्। यद्यपि लादेशे कृते विकरणेन नित्यत्वात् अडबाध्यते। यद्यपि यदा लादेशः कृत जाता है तो लादेशे कृते विकरणेन नित्यत्वात्, लादेशे कृते तत्र विकरणानि भवन्ति। कृतेऽपि लादेशे विकरणं भवन्ति, विकरणाः भवन्ति अकृतेऽपि। तो यद्यपि कृतेऽपि लादेशे विकरणेन नित्यत्वात् अड् बाध्यते, तथापि यस्य लक्षणान्तरेण निमित्तं भिन्नते न तत् अनित्यम् इति नियमः। लक्षणान्तरेण अन्येन सूत्रेण निमित्तं विहन्यते न तत् अनित्यम्, तत् अनित्यं न भवति। तत्र उभयोः निमित्तयोः, तत्र लादेशोऽपि नित्यः अडागमोऽपि नित्यः, उभयोः नित्ययोः परत्वात् अट् प्राप्नोति। अत्र शंका क्रियते, ननु परत्वात् अडागमः तस्य तु धातुभक्तत्वात्। अडागमः यदा नित्यः परत्वात् अडागमः क्रियते तस्य तु धातुभक्तत्वात्, अर्थात् धातुम् उद्दिश्य तत्र अडागमस्य विधानं भवति। तो धातुभक्तत्वात् अडव्यवधायकत्वात् सिद्ध्यति आत्मनेपदम्, अर्थात् अडव्यवधायेपि अत्र आत्मनेपदस्य नियमनं भवति, न कश्चन दोषः। उच्यते नैष दोषः तत्र अन्तरङ्गत्वात् लादेशेषु कृतेषु। यदा लादेशस्य अन्तरङ्गत्वात् विधानं भवति, पूर्वं नित्यत्वात् विकरणेषु कृतेषु अडागमः विकरणान्तभक्तत्वात् धातुर्व्यवधायकः। अत्र लादेशु कृतेषु पूर्वं नित्यत्वात् विकरणेषु कृतेषु, तो कृतेषु नियमात् पूर्वमेव लादेशु कृतेषु नियमात् पूर्वमेव अत्र विकरणेषु कृतेषु पूर्वं विकरणं भवति, विकरणाः भवन्ति, तदनन्तरम् अडागमः विकरणान्तभक्तत्वात्। अत्र विकरणेन विकरणान्तभक्तत्वात् विकरणः अन्ते यस्य स इति विकरणान्तः, विकरणान्तभक्तत्वात् धातोः व्यवधायकः अत्र व्यवधानं भविष्यति। यदा व्यवधानं भविष्यति तदा अत्र लादेशः न स्युः इति तात्पर्यम्। अतएव अत्र न्यादिभ्यः परे विष्यादयः निरन्तराः न सम्भवन्ति इत्यात्मनेपदाप्रसङ्गः। तो न्यादिभ्यः परे विष्यादयः निरन्तराः न सम्भवन्ति, मध्ये अडः व्यवधानस्य सत्त्वात्। अतः नेर्विषय इत्यनेन आत्मनेपदस्य अप्रसङ्गः स्यात् इति तात्पर्यम्। यतो निपूर्वकात् विषधातोः आत्मनेपदस्य नियमनं भवति। यदा अडागमस्य व्यवधानं भवति तदा पूर्वं नि इति स्यात्, अनन्तरम् अट् इति स्यात्, अनन्तरं विष इति। फलतः अव्यवहितस्य नि इत्यस्मात् विषधातोः अभावात् अत्र निर्विषय इति सूत्रेण आत्मनेपदस्य नियमनं न सम्भवति इति
तत्र हृदये विचार्य भाष्यकारस्य कथनं वर्तते। इत्येव भाष्ये चोद्यम व्यवस्थाप्यते, अर्थात तस्मात् आत्मनेपदस्य उपसंख्यानं करणीयम् इति वाक्यं वर्तते। अत्र भाष्यकारः कथयति अंतरंगस्तर्हि लादेशः यतो हि परनित्यन्तरांगापवादानाम् उत्तरोत्तरं बलीयः इति नियमसत्त्वात् परात् नित्यं बलवत् नित्यात् तत्र अंतरंगः बलवत् अंतरंगादपि अबाधः बलवान् परनित्यन्तरांगावादानाम् उत्तरोत्तरं बलीयः। अत्र लादेशः अंतरंगः। कथम अंतरंगः? अंतर्भूत निमित्तकत्वम् अंतरंगत्वम्, बहिर्भूत निमित्तकत्वम् बहिरंगत्वम्। अत्र यह लादेशः केवलं लमात्रम् अपेक्षते। तत्र लकारमात्रस्य अपेक्षत्वात् अत्र लादेशः अंतरंगः भवति। अडागमः तत्र लकार विशेषापेक्षकः, तत्र लकार विशेषम् आश्रयति। अयं तु सामान्यं लकारम् आश्रयति। फलतः अत्र अडागमस्य लकार विशेषापेक्षत्वात् तत्र बहिरंगत्वं भवति। अतः अडागमात् पूर्वं लादेशः, अनन्तरम् अडागमः, अनन्तरं विकरणः। फलतः कश्चन दोषः भवति इति प्रतिपादितवान् भाष्यकारः। अत्र उद्योतकारः किमपि स्वकीयं विचारं प्रस्तौति। उभयोर्लाश्रययोः कथम अंतरंग बहिरंगत्वे अत आह यतो हि अडागमोऽपि लाश्रयः। एवमेव आत्मनेपदमपि लाश्रयम्। तर्हि कथम अत्र बहिरंगत्व अंतरंगत्व भावः? एतस्मिन् विषये अत्र एव प्रदीपकारः कथितवान् लकारमात्रापेक्षत्वात् अंतरंगत्वं लादेशस्य, अडागमस्य लकार विशेषापेक्षत्वात् बहिरंगः। अत्र परनिमित्तकत्वात् अडागमः बहिरंगः इति वक्तुं युक्तम्। अत्र उद्योतकारः कथयति परनिमित्तकत्वात् अडागमः बहिरंगः इत्युक्तम्, पूर्णनिमित्तकत्वात् अंतरंगः लकारः इति वक्तव्यम्। तस्मिन्निति परिभाषा सापेक्षत्वात् तस्य परनिमित्तत्वं चेत् स्यात् तस्मिन्निति परिभाषा इत्यस्य उपस्थितिः तत्र भवेत्। विशेषापेक्षत्वेपि न बहिरंगत्वम् इति प्रागुक्तम्। तो अल्पापेक्षत्वम् अंतरंगत्वं, बहुआपेक्षत्वं बहिरंगत्वं, विशेषापेक्षत्वं बहिरंगत्वं, तत्र सामान्यापेक्षत्वम् अंतरंगत्वम् इत्यपि अंतरंग बहिरंग भावः अत्र नास्ति। व्याख्यात्र सिद्धान्तिनोः अंतरंगस्तर्हि इत्युक्तिर्भाष्ये यद्वर्तते तत्कथम्? विधिवाक्येन येषाम् एकवाक्यताश्रयणात् नियमो अंतरंगः इत्यर्थः। विधिवाक्येन येषाम् एकवाक्यताश्रयणात्, अर्थात विधिवाक्येन येषाम् एकवाक्यताश्रयणं भवति सः नियमः अंतरंगः भवति। उत्सर्गकार्यं चान्तरंगम् इति सस्सुट्कात् इति सूत्रे भाष्ये स्पष्टम्। फलतः अत्र अंतरंगलादेशः यः अंतरंगः भवति सः कथम अंतरंगः भवति? विधिवाक्येन एकवाक्यताश्रयणात् तत्र लादेशः अंतरंगः भवति। तत्र विधिवाक्यस्य अनाश्रयणात् अडागमः तत्र बहिरंगः भवति। एव रूपेण अंतरंग बहिरंग भावः इति कथनं वर्तते नागेशस्य। अनन्तरं तत्र भाष्यं वर्तते नैतद् विवदामहे अंतरंगो नान्तरंग इति। अर्थात अत्र विवादः नास्ति, अयम् अंतरंगः अस्ति, अयम् अंतरंगः नास्ति इति। अत्र तु विचारः वर्तते यत् अत्र
पूर्वं लादेशः भवतु अडागमो भवतु अस्तु अयं नित्यः अंतरंगः अंतरंगः नित्यः अस्तु तयं नित्यः नित्यश्च अंतरंगश्च अयं लादेशः नित्योऽपि वर्तते अंतरंगोऽपि वर्तते अत्र खलु लादेशे कृते त्रीणि कार्याणि युगपत् प्राप्नुवन्ति यदा लादेशः क्रियते त्रीणि कार्य एककालावच्छेदेन प्राप्नुवन्ति किं किं प्राप्नुवन्ति तत्र विकरणाः अडागमः नियमः इति अत्र विकरणानामपि प्राप्तिर्भवति अडागमस्यापि प्राप्तिर्भवति नियमस्य अर्थात आत्मपदस्य प्राप्तिर्भवति तद्यदि सर्वतो नियमो लभ्येत कृतं स्यात् यदि पूर्वं नियमः स्यात् अनन्तरम् अडागमः स्यात् अनन्तरं विकरणं स्यात् तर्हि न कश्चन दोषः तत्तु न लभ्यं किन्तु तथा न भवति अथा विकरणात् पूर्वम् अड् इति चेत् अत्र विकरणात् पूर्वम् अड् स्यात् तर्हि अड् लभ्येते एवमपि कृतं स्यात् एवमपि तत्र कर्तुं शक्यते तत्तु न लभ्यं तदपि लभ्यं न भवति कथं न लभ्यं भवति आंगात् पूर्वं विकरणः एषितव्यः आंगात् अर्थात आंग कार्यं भवति अडागमः यतोहि तत्र लुङ् लङ् लृङ् षुड्दात्तः इति सूत्रं वर्तते अडागम विधानाय तस्य सूत्रस्य किं तात्पर्यमस्ति इति तावत् विचारणीयं भवति तत्सूत्रं किं विदधाति तत्र अडागम विदधाति तत्र अंगस्य अडागम विधानं क्रियते तेन सूत्रेण तस्य सूत्रस्य तावत् वृत्तिर्भवति यत् कथयामि तावत् तत्र एषु परेषु अंगस्य अडागमस्य सचोदात्तः लुङ् लङ् लृङ् षडुदात्तः इति सूत्रं वृत्ति भवति एषु परेषु अर्थात लुङ् परेषु लङ् परेषु लृङ् परेषु अंगस्य अडागमः स्यात् एवमेव अर्थः भवति तत्र आड्जादीनां फलतः अत्र आङ्गकार्यम् अडागमकार्यं वर्तते नियम पदेन आत्मपदस्य परस्मैपदस्य वा ग्रहणं भवति इति तस्य तात्पर्यं वर्तते अथापि विकरणात् पूर्वम् अट् लभ्येत एवमपि कृतं स्यात् तत्तु न लभ्यं किं कारणम् आङ्गात् पूर्वं विकरणः अर्थात अडागमात् पूर्वं विकरणः एषितव्यः कुत्र तरतः तरन्ति इत्येवमर्थम् यतोहि अत्र आङ्गकार्यस्य प्राप्तिरेव नास्ति तरतः तरन्ति फलतः अत्र विकरणाः भवन्ति विकरणस्य अनन्तरं तत्र एतत् सर्वं सिद्ध्यति अडाभ्यामपि अन्यत् आङ्गात् पूर्वम् एषितव्यं यथा उपार्च्छत् इति अत्र अडागमस्य प्राप्तिर्भवति अत्र आडागमस्य प्राप्तिर्भवति अत्र आड् इति भवति अत्र तदैव अन्यत् आंगम नाम तो अडाभ्याम अपि अन्यत् आंगम किं वर्तते रिच्छ आदेशः पश्यर्च्छ धौषि तत्र पराग्रहाद्वा इत्यनेन अत्र रिच्छ इति आदेशः भवति तदपि आंगकार्यं वर्तते तो तत्र अडाभ्याम अपि अन्यत् यत् आंगम तत्पूर्वम् एषितव्यं भवति अत्र रिच्छ इति पूर्वं भवति अन्यथा तत्र हि अटि कृते साटकस्य रिच्छ भावः प्राप्नोति चेत् पूर्वम् अडागमः स्यात् तर्हि यदागमः तद्गुणीभूतात् तद्ग्रहणेन गृह्यते इति नियमात् अत्र अड्विशिष्टस्य धातोः रिच्छ भावः स्यात् फलतः अत्र रिच्छ भावः पूर्वं भवति अनन्तरम् अडागमः इति तत्र तात्पर्यं भगवता भाष्यकारेण प्रतिपादितं पूर्वं चेत् अडागमः क्रियते तर्हि साटकस्य धातोः रिच्छ भावः स्यात् इति तात्पर्यमस्ति
अत्र प्रश्नः भवति, ननु च रिच्छि भावे कृते शब्दान्तरस्य अकृतः अट् पुनराट् भविष्यति। शब्दान्तरस्य प्राप्नोन् विधि अनित्यम् इत्यस्य कथनात् अत्र रिच्छ भावे कृतेपि शब्दान्तरस्य इति नियमात् अत्र अकृतः आट् पुनः आट् भविष्यति। अत्र तदा उच्यते पुनः आट् यदि भवति तदा तत्र अपरः दोषः स्यात्। कः दोषः स्यात्? पुनः रिच्छि भावः स्यात्, पुनः रट् पुनः राट् पुनः रिच्छ भावः पुनराट् एवं चक्रक दोषः भविष्यति। पूर्वं रिच्छ भावः भवति, अनन्तरम् आडागमः, पुनः रिच्छ भावः पुनराटगमः, पुनः रिच्छ भावः पुनराटगमः एवं चक्रकं पुनः रिच्छि भावः पुनराट् इति चक्रकम् अव्यवस्था प्राप्नोति। अत्र व्यवस्था भविष्यति। भाष्यकारः कथयति नैष दोषः, अत्र चक्रक इति दोषः न भवितुमर्हति। कथं न भवितुमर्हति? यावत् उच्यते आङ्गात् पूर्वं विकरणः एषितव्यः। यत् कथनं वर्तते आङ्गकार्यात् पूर्वं विकरणः, आङ्गकार्य अर्थात् अङ्गोद्देश्यकं यत् कार्यम्, अत्र अङ्गोद्देश्यकं कार्यं किमस्ति? अत्र अङ्गोद्देश्यकं कार्यमस्ति तावत् आडागम तत्र आङ्गात् पूर्वं विकरणः एषितव्यः। तरतः तरन्ति इत्येव अर्थम्। यतोहि तरतः तरन्ति अत्र आङ्गकार्यं न प्राप्नोति। अत्र लट् लकारः, फलतः अत्र पूर्वं विकरणाः भवन्ति आङ्गात् पूर्वं। भवेत् सिद्धं यत्र विकरणाः नित्या आङ्गम नित्यम्, अर्थात् तरित् तरतः तरित् इत्यादिषु स्थलेषु यत्र विकरणाः नित्याः आङ्गम नित्यं वर्तते तत्र आङ्गात् पूर्वं विकरणाः भवन्तु नाम। यत्र तु उभयं नित्यं तत्र किं स्यात्? यत्र तु उभयं नित्यं परत्वात् तत्र आङ्गं तावद् भविष्यति। यथा अतरत् इत्यादिषु स्थलेषु तत्र आङ्गं कार्यम्, आङ्गकर्मी नाम अडागम कार्यं पूर्वं स्यात्, अनन्तरं विकरणकार्यम् इति अत्र सम्पादितम्। तत्र यदपि उच्यते अडाढ्यामपि अन्तरङ्गं पूर्वम् एषितव्यम् उपार्च्छत् इत्येवर्थम्। तो अडाढ्यामपि यत् अन्यत् आङ्गं कार्यम्, अन्यत् आङ्गं कार्यं नाम तत् रिच्छ आदेश रूप आङ्गकार्यं यद् वर्तते तत् पूर्वं भविष्यति। तत्र किं स्यात्? अस्तु तत्र आट् कृते साट्कस्य रिच्छ भावः स्यात्। रिच्छ भावे कृते सति शब्दान्तरस्य अकृतः आड् इति कृत्वा पुनः आड् भविष्यति इति तात्पर्यम्। तत्र यदुच्यते ननु चोक्तं पुनः रिच्छ भावः पुनराट् इति चक्रकम् अव्यवस्था प्राप्नोति। चक्रक विषये यः दोषः दत्तः एवं रूपेण उच्यते नैष दोषः, अत्र दोषः न भवति। चक्रकेषु इष्टितो व्यवस्था इति भाष्यकारः व्याख्यातवान्। किन्तु चक्रकेषु इष्टितो व्यवस्था इति यत् कथनं वर्तते तस्य पूर्व तत्र तस्य मुख्यं प्रतिपाद्यं किं भवति, किञ्च विचार्यते अनेन। उच्यते अत्र एतस्य संपूर्णं व्याख्यानं प्रस्तौति प्रदीपकारः। स कथयति व्यवस्थाकारिणा शास्त्रेण भाव्यम् इति व्यवस्था हेतुः पुनः प्रवृत्तिर्न भविष्यति इत्यर्थः। अर्थात यदा साटकस्य स्थाने रिच्छ भावः संजातः पुनः आटः प्राप्ते सत्वात् आडागमः भविष्यति, फलतः अनन्तरम् उपार्च्छति इत्यत्र पुनः रिच्छ भावस्य प्राप्तिः न भविष्यति इत्येव रूपेण प्रवृत्ति भवति। अतः व्यवस्थाकारिणा शास्त्रेण भाव्यं व्यवस्था हेतु पुनः प्रवृत्तिर्न भविष्यति इत्यर्थः। तदेवं स्थम एतत् अंतरंगत्वात् लादेशेषु कृतेषु पुनः परत्वात् आडागमः। इस एवं स्थिते परत् अंतरंगत्वात् लादेशेषु कृतेषु व्यवस्थापितमेतत्। यथा धातुः
भवति, तस्मात् लङ्गादयः लकाराः, अनन्तरं लादेशः, अनन्तरम् अडागमः आडागमो वा, अर्थात यह अजादि धातु तत्र आडागमः, यह अजादि धातु तत्र अडागमः, एवं रूपेण क्रमः भवति। धातोः लकारः, अनन्तरं लादेशः, अनन्तरम् अडागमः, अजादिषु आडागमः, एषः क्रमः क्रियते। न चायं नियमः शब्दान्तरस्य प्राप्नुविधिर्नित्यो भवति, न तु शब्दान्तरादिति। यतो अडागमस्य अनित्यत्वं विकरणस्य नित्यत्वम् इति यत् कथितम् अनेन तत् शोभनं नास्ति। कथं? कृताकृतप्रसंगित्वात् तत्र अडागमोऽपि नित्यः विकरणोऽपि नित्यः। अंगत्वकृत्याश्रयणाद्वा नास्ति शब्दान्तर प्राप्तिः। अत्र तत्र अंगत्वाकृत्याश्रयणाद्वा नास्ति शब्दान्तर प्राप्तिः। अतः तत्र अटः प्राप्ति तथा नास्ति। फलतः अत्र द्वयोः नित्ययोः सत्त्वात् पूर्वं तत्र लादेशः, अनन्तरं विकरणः, अनन्तरम् अडागमः, अनन्तरं विकरणः इत्येषः क्रमः स्वीकृतः इति चक्रकेषु इष्टतो व्यवस्था इत्यस्य तात्पर्यम्। तो अनेन समागतं तत्र सम्यक्तया विचारः। यत्र धातोः लकारे सति पूर्वं तत्र लादेशः, यस्मात् तत्र परस्मैपदस्य नियमनं भवति तत्र परस्मैपदं, यत्र आत्मनेपदस्य नियमनं प्राप्तं भवति तत्र आत्मनेपदम्, अनन्तरम् अडागमः, अनन्तरं विकरणः इति क्रमः कश्चन आश्रितः वर्तते भगवता भाष्यकारेण इष्टतो व्यवस्था इति कथनेन। अतः न कश्चन दोषः। तेन अत्र षदेशितः इति सूत्रेणापि व्यवस्था भवितुमर्हति। सर्वत्र निर्विषय इति सूत्रेण व्यवस्था भवितुमर्हति, न कश्चन दोषः इति सम्यक्तया प्रतिपादितम्। निर्विषय इति विषये किञ्चित् अत्र विचार्यते। अथवा नेरिति नैषा पंचमी, निर्विषय इत्यत्र पंचमी नास्ति। ने इत्यस्मात् परात् विषधातोः आत्मनेपदस्य नियमनं भवति। अत्र ने इति पंचमी तथा नास्ति। का तर्हि विशेषण षष्ठी, अत्र विशेषण षष्ठी भवति। नेः यः विशिः, नेः विशिष्टः यः विशिः अर्थात विषधातु। कश्च विशिः, कश्च नेर्विशिः विशेष्यः, कश्च नेर्विशिः विशेष्यः विशिः। अर्थात नि इति उपसर्गेण विशिष्टः यः विशिः तस्य ग्रहणं भवति। तो तस्य ग्रहणं वैशिष्ट्यं तत्र व्यवधानेऽपि भवति, अव्यवधानेऽपि भवति। अतः अत्र नेः अव्यवहितः विशिः इति न श्रेणीयम्। नेः विशिष्टः विशिः इति आश्रयणीयम्। तेन नेः विशिष्टः विशिः व्यवधाने सत्ये भवति, अव्यवधाने भी भवति। फलतः अत्र निविशते यथा सिद्ध्यति तथैव न्यविशत इत्यपि सिद्ध्यति। अतः न कश्चन दोषः। अतः भाष्यकारः कथयति व्यवहितश्चापि शक्यते विशेषयितुम्। व्यवधानेऽपि तत्र विषधातुः नेः विशिष्टः भवति। नेः इति षष्ठी। कथं षष्ठी? विशेषण षष्ठी। तो नेः विशिष्टः विश् धातुः यः भवति, तस्मात् आत्मनेपदस्य नियमनं भवति इति सूत्रार्थः सम्पद्यते। एकं समाधानम्। अपरमपि समाधानं वर्तते। अथवा निरपि पदं विशिरपि पदं। निरपि इति पदं वर्तते, विशिरपि पदमिति। पदविधिश्च समर्थानां। पदविधि कुत्र भवति? समर्थानां पदविधिः भवति। तेन अव्यवधाने अव्यवहितेऽपि सामर्थ्यं भवति, व्यवहितेऽपि सामर्थ्यं भवति। फलतः अत्र निर्विषय इत्यत्र कश्चन दोषः नास्ति। व्यवधानस्य अडः व्यवधाने सत्यपि तत्र कार्यं कर्तुं शक्यते। अतः अत्र सर्वमपि सुव्यवस्थितं भवति। एवं रूपेण
स्वकीयं सिद्धांतं सर्वमान्यं सिद्धांतं प्रतिपादितवान् शदेः शितः इति सूत्रभाष्य प्रसंगे तत्र धातुरूपाणां विचार विषये अग्रे सूत्रं भवति पूर्ववत्सनः। पूर्ववत्सनः इति यत् सूत्रं वर्तते सः कथयति यत् सनः पूर्वः यः धातुः तेन तुल्यं सन्नन्तादपि आत्मनेपदं स्यात्। अतीव शोभनं स्वरूपं वर्तते। यतो हि यः धातुः पूर्वम् आत्मनेपदी भवति तस्मात् सनः सन् प्रत्ययः क्रियते। यथा एध धातुः वर्तते, एध धातोः एधितुम् इच्छति इति विग्रहे यदा ए धातुः सन् प्रत्ययः क्रियते तत्र द्वित्वादिकार्ये सति एदिधिष इत्यवस्थायां तत्र अत्र धातु संज्ञायां जातायां संज्ञको इत्यादि सूत्रेण तत्र नहीं तत्र सूत्रं वर्तते धातु संज्ञा विधायकं तत्र तस्मात् सनाद्यन्ता धातवः इति सूत्रेण अत्र धातु संज्ञायां जातायां अत्र यदा लट् लकारः भवति तदा प्रश्नः भवति अत्र तु अयं धातुः एदि धिष इति भिन्नः धातुः भवति। फलतः अत्र आत्मनेपदनिमित्तहीनात् एदि धिष इति धातोः परस्मैपदस्य प्राप्तिः भवति। तं प्रबाध्य पूर्ववत्सनः इति सूत्रं कथयति। यतो हि पूर्वं सनः विधानात् पूर्वम् अयं धातुः आत्मनेपदी वर्तते। फलतः तद्वत् सन्नन्तादपि आत्मनेपदस्यैव नियमनं भविष्यति इति प्रतिपाद्यते पूर्ववत्सनः इति सूत्रम्। अत्र तादृश एव विचारः अत्र भवति। कीदृशः विचारः अत्र वर्तते? किमिदं पूर्वग्रहणं सनपेक्षं प्राक् सनः येभ्यः आत्मनेपद उक्तं तेभ्यः सन्नन्तेभ्योऽपि भवति इति। अत्र पूर्व शब्दः संबंधी शब्दः। संबंधी शब्दत्वात् कमपि अवधिम अपेक्षते। तत्र कः अवधिः अभिप्रेतः इति मत्वा इति प्रश्नः भवति। किमिदं पूर्वग्रहणं सनपेक्षम् अर्थात् प्राक् सनः येभ्यः धातुभ्यः आत्मनेपदम् उक्तं तेभ्यः सन्नन्तेभ्यः आत्मनेपदं भवति। अथवा योगापेक्षं वर्तते। योगापेक्षम् इत्यत्र योगेस्थेभ्यः धातुभ्यः विधानात् योगेभ्यः विहितम् इत्युच्यते। अर्थात प्राग एतस्मात् योगात् येभ्यः योगेभ्यः आत्मनेपदम् उक्तम्। अर्थात तत्र योगापेक्षं किं तात्पर्यं योगापेक्षम् इत्यस्य? योगेभ्यः धातुभ्यः योगेभ्यः विहितम् इत्युच्यते। तो अत्र योगेभ्यः धातुभ्यः विधानात् तत्र सनः विधानं योगेभ्यः धातुभ्यः भवति। तेव तत्र लकारादि लकाराणां भवति। एवमेव व्यवस्था तत्र जायते। तो योगेभ्यः धातुभ्यः आत्मनेपदस्य नियमनं भवति। योगापेक्षं प्राग् एतस्मात् योगेभ्यः तत्र ये आत्मनेपदमुक्तं तेभ्यः सन्नन्तेभ्यः आत्मनेपदं भवति इति अत्र विचारः सञ्जातः। किम् अत्र एतस्य तात्पर्यं जायते? अत्र भाष्यकारः कथयति
यदि सनपेक्षम निमित्तम अविशेषितम भवति पूर्वत्सनः इति न ज्ञायते किमन्तात् भवितव्यमिति। अथ योगापेक्षम उत्तरत विधिर्न प्रकल्पित भुक्षते उपयुयुक्षते इति। अर्थात उभयत्र दोषः अत्र प्रदर्शयति। भाष्यकार यदि सनपेक्षम अर्थात प्राक्सना येभ्यः आत्मनेपदम् उक्तं तेभ्यः सनन्तेभ्यः आत्मनेपदं भवति तद्वत् इति उच्यते। तत्र निमित्तम् अविशेषितं स्यात्। निमित्तं किमस्ति? सनः पूर्वं तत्र ये धातवः एवं भूताः सन्ति येभ्यः आत्मनेपदस्य नियमनं जातमासीत्। अत्र निमित्तम् अविशेषितं भवति पूर्वत्सनः न ज्ञायते किमन्तात् भवितव्यम् अर्थात सन्नन्तात् तत्र आत्मनेपदं भवितव्यम् अन्यथा केवलात् तस्मात् तत्र भवितव्यम् एवं तत्र तादृशः विचारः न ज्ञायते किमन्तात् भवितव्यम् इति। अथ योगापेक्षम् अर्थात तत्र सन्नन्तात् इति विषये तत्र प्रश्नः तत्र उत्तरत्र विधिर् प्रकल्पेत बुभुक्षते उपयुक्षते एतदपि सन्नन्तान्तं वर्तते। अत्र उत्तरत्र विधिर्न प्रकल्पेत। अत्र उत्तरत्र विधि न प्रकल्पेत बुभुक्षते उपयुक्षते उपयुयुक्षते इति विषये इत्थम् अत्र विचारः सञ्जातः। भाष्यकारः अत्र पृच्छति भवतु अत्र यथेच्छस्तथास्तु भवान् किं वाञ्छति एतस्मिन् विषये। अत्र एवं वाञ्छति यत् प्राक्सनः येभ्यः आत्मनेपदं तेभ्यः सनन्तोभ्यः भवति इति अयं वा पक्षः अथवा अयं पक्षः योगापेक्षं प्राग् एतस्मात् योगात् येभ्यः योगेभ्यः आत्मनेपदम् उक्तं तेभ्यः सनन्तेभ्योऽपि आत्मनेपदं भवति इति पक्षः वर्तते। अस्तु तावत् सनपेक्षम् प्राक्सनः येभ्यः आत्मनेपदम् उक्तं तेभ्यः सनन्तेभ्यः आत्मनेपदं भवति इति पूर्वम् अस्माभिः स्वीक्रियते। तेन किम् आयातम्? तदा उच्यते ननु चोक्तं निमित्तम् अविशेषितं भवति। तत्र निमित्तम् अविशेषितं स्यात् इति उक्तं वर्तते। निमित्तं च उच्यते भाष्यकारेण कथितं निमित्तं च विशेषितं भवति। अत्र निमित्तम् अविशेषितं न भवति। कथं? सनम् एव अत्र निमित्तत्वेन अपेक्षिष्यामहे। अत्र निमित्तेन किं वर्तते? सन् सन्नन्तात् आत्मनेपदं भवति इत्युच्यते। तर्हि सनम् एव अत्र निमित्तत्वेन अपेक्षिष्यामहे। पूर्ववत् सनः आत्मनेपदं भवति। पूर्ववत् अर्थात् यथा सनः पूर्वम् आत्मनेपदस्य नियमनं जातं तस्मात् सन्नन्तादपि तस्मात् धातोः आत्मनेपदस्य नियमनं भवति इति रूपेण तत्र जायते। कुतः? सन इति सनेव तत्र प्रत्याशस्य उपस्थितो भवति। अथवा पुनरस्ति योगापेक्षम योगापेक्षम उच्यते। अत्र उच्यते ननु चोक्तम् उत्तरत्र विधिर्न प्रकल्पेत बुभुक्षते उपयुयुक्षते इत्यत्र। अत्रापि भाष्यकारः कथयति विधिश्च प्रक्लिप्तः। अत्र विधिः स्वीकृतः वर्तते प्रकृता स्वीकृतः। कथम्? उत्तरत्रापि पूर्ववत् सनः इत्येव अनुवर्तिष्यते। उत्तर सूत्रादि विषयेपि पूर्ववत् सनः इत्यस्य अनुवर्तनं भवति। तेन उत्तरेषु योगेषु वाक्यभेदेन पूर्ववत् सनः इत्येतत् सम्बध्यते तत्र। अतः प्रपूर्वकात् उपपूर्वकात् अपि धातोः आत्मनेपदं भवति तथा यथा बुभुक्षते इत्यत्रापि सन्नन्तात् भवति उपयुयुक्षते इत्यत्रापि भवति। एवं न कश्चन दोषः। अत्र प्रश्नः भवति किमर्थं पुनः इदम् उच्यते अर्थात् पूर्ववत् सनः इति सूत्रस्य का आवश्यकता इति प्रश्नः भवति। उच्यते पूर्ववत् सनः इति शदि म्रियेत्य
शदि म्रियत्यर्थम अर्थात शद धातु इत्यर्थम पूर्वत्सना इति सूत्रम वर्तते, मृ धातु इत्यर्थः इति पूर्वसना इति सूत्रम वर्तते। शदि म्रियत्यर्थो अयम आरंभः। शदि म्रियतिभ्याम सन्नन्ताभ्याम आत्मनेपदम मा भूत अर्थात शद धातोः एवं मृ धातोः यदा आत्मनेपदस्य विधानं भवति तदा तत् आत्मनेपदम् एतस्मात् धातोः अर्थात शद धातोः मृ धातोः न भवेत्। एवं अत्र प्रश्नः भवति। एतस्य विषये तत्र भाष्यकारः कथयति। पूर्वं तत्र वार्तिकं वर्तते। इतरथा हि ताभ्यां सन्नन्ताभ्याम आत्मनेपद प्रतिषेधः। इतरथा हि अनुच्यमानेस्मिन् शदि म्रियतिभ्याम सन्नन्ताभ्याम आत्मनेपदस्य प्रतिषेधो वक्तव्यः। षत्सति मुमूर्षति अर्थात यद्यपि किमपि सूत्रम आत्मनेपदस्य निषेधकं नास्ति, इतरथा अनुच्यमानेस्मिन् शदस्मृतिभ्याम सन्नन्ताभ्याम आत्मनेपदस्य पुनः तत्र प्रतिषेधः करणीयः। तत्र यद्यपि कथनं नास्ति यत् शदस्मृतिभ्याम सन्नन्ताभ्याम एवं रूपेण आत्मनेपदस्य नियमनं भवति, तथापि अनुच्यमानेस्मिन् शदस्मृतिभ्याम सन्नन्ताभ्याम आत्मनेपदस्य प्रतिषेधः अत्र कथनीयः। येन षत्सत् इति रूपं स्यात् मुमूर्षत् इति रूपं स्यात् इति तात्पर्यम्। एतस्य उद्योतकारः तत्र किमपि तत्र व्याख्यानमपि वक्ति। शदि म्रियति परतयापि तत्परतया अव्याख्याने अन्यथा व्याख्याने इति भावः। विधायकतया व्याख्यातेन अनेनैव प्राप्तस्य प्रतिषेधो वाच्यः इति तात्पर्यम्। अर्थात अत्र एतस्य वाक्यस्य आवश्यकता वर्तते यत् सन्नन्ताभ्याम ताभ्याम अर्थात शद म्रियतिभ्याम आत्मनेपद सन्नन्ताभ्याम आत्मनेपदस्य प्रतिषेधः कथनीयः। अत्र पुनः विचारः भवति कथं पुनः पूर्वसनः इत्यनेन शद म्रियतिभ्याम सन्नन्ताभ्याम आत्मनेपदस्य प्रतिषेधः शक्यः विज्ञातुम्। अर्थात अत्र पूर्वत्सनः इति सूत्रं वर्तते तत्सर्वत्र प्राप्तिर्भवति सन्नन्तात् धातोः। चेत् पूर्वं सः धातुः आत्मनेपदी तर्हि तस्मात् आत्मनेपदस्य नियमनं भविष्यति। यदि परस्मैपदी तर्हि परस्मैपदस्य नियमनं भविष्यति। तत्र कथम् एतस्य कथनं वर्तते पूर्वसनः इत्यनेन शद म्रियतिभ्यां सन्नन्ताभ्यां आत्मनेपदस्य प्रतिषेधः शक्यः विज्ञातुम्। अत्र उच्यते वति निर्देशोऽयम्। पूर्ववत्सना इत्यत्र यः वत् प्रत्ययः वतु प्रत्ययः वर्तते तेन तुल्यं क्रिया चेत् वतिः इति सूत्रेण वति प्रत्ययः। कामचारस्य वति निर्देशो वाक्यशेषं समर्थयितुम्। वति निर्देशे तत्र वाक्यशेषं समर्थयितुं कामचारः स्वेच्छा वर्तते। तद्यथा उशीनर वन्मद्रेषु सन्ति यवाः इति वाक्यं वर्तते। यथा उशीनर देशे यवाः सन्ति तथैव मद्रदेशेऽपि सन्ति। तो उशीनर वन्मद्रेषु सन्ति यवाः मद्रेषु यवाः सन्ति न सन्ति इति प्राप्तं भवति। एवं मातृवदस्य कलाः सन्ति न सन्ति। यत्र मातृवत् अस्याः कलाः सन्ति न सन्ति, अस्याः बालिकायाः कलाः सन्ति। एवं रूपेण कश्चन विचारः भवति। एवं इहापि तथैव विचार्यते। पूर्ववत् भवति न भवति, भवति न भवति। तो पूर्ववत् भवति न भवति इति उभयोः प्राप्तिर्भवति। तो न भवति इत्येदं वाक्यशेषं समर्थयिष्यामः। अत्र शदि म्रियतिभ्यां पूर्वत्सनः न भवति, पूर्वत्सन्नन्तात् तत् आत्मनेपदं भवति। यतो हि उभयोः विकल्पयोः प्राप्तयोः तत्र एकस्य कस्यचित् विकल्पस्य चयनं क्रियते। क्वचित् सन्त भवति इति कल्प्यते, क्वचित् न भवति इति कल्प्यते। एवं रूपेण पूर्वत्सनात् तत्र पूर्वत् तत्र भवति
यथा एदिधिषते इत्यादिषु भवति। अत्र मृधातोः शब्दधातोः न भवति, तेन शिशत्सि मुमूर्षत इत्यादि रूपं सिद्ध्यति। यथा पूर्वयोः योगयोः सन्नन्ताभ्याम् आत्मनेपदं न भवति, एवं इहापि शदि म्रियतिभ्यां सन्नन्ताभ्याम् आत्मनेपदं न भवति एवं कल्पते। अत्र पुनः विचारः भवति, यदि तर्हि शदि म्रियत्यर्थोऽयम् आरम्भः विधिर्न प्रकल्पते तर्हि अशिशिषते शिशैषते अत्र कथम यदि तर्हि शदिमृत्तिभ्यार्थम अयम् आरम्भः, तो अत्र आशिशिषते शिशैषते अत्र कथम तत्पूर्वस्रायत्वेन सूत्र विधि स्यात्। उच्यते अथ विध्यर्थः शदिमृत्तिभ्यां सन्नन्ताभ्याम् आत्मनेपदं प्राप्नोति। तो शदिमृत्तिभ्यां सन्नन्ताभ्याम् अपि आत्मनेपदं प्राप्नोति। तत्र किं करणीयम्? अत्रापि यथा विधिर्न स प्रकल्पते तो अत्र न स्यात्। विध्यर्थः प्रकल्पते शदिमृत्तिभ्याम्, अत्र तत्र अयं तत्र आक्षेपः वर्तते। यदि तर्हि शदिमृत्तिभ्याम् अर्थायमरम्भः विधिर्न प्रकल्पते, तत्र निषेधे एव स्वरूपं तस्य स्यात्, तर्हि विधि स्वरूपं तस्य न स्यात्। अशिष्यते शिशासयते चेत् विध्यर्थम् एतस्य स्वरूपं स्वीक्रियते, तर्हि शदिमृत्तिभ्यां सन्नन्ताभ्याम् आत्मनेपदं प्राप्नोति। अत्र किं करणीयम्? उच्यते यथेच्छसि तथास्तु। भवान् किं वाञ्छसि? एतत् सूत्रं निषेध सूत्र रूपेण स्वीकरोति वा तत्र, अथवा तत्र एतस्य स्वरूपं स्वीकरोति भवान् तत्र विकल्प रूपेण, अर्थात एतस्य स्वरूपं भवान् तत्र निषेध सूत्र रूपेण स्वीकरोति वा विधि सूत्र रूपेण स्वीकरोति? केन रूपेण एतस्य स्वरूपं भवता स्वीक्रियते इति प्रश्नः। अत्र उच्यते, अत्र एतस्य स्वरूपस्य विषये यत् प्रकल्पनं वर्तते तत्रस्ति। अत्र यथेच्छस्तथास्तु पूर्वम् एवं भाष्यकारः कथयति। यदा भाष्यकारः तत्र अस्तु तावत् प्रतिषेधार्थः तत्तु च ननु विधिर्न प्रकल्पते विधिस्वरूपं न स्यात्, विधि तदा उच्यते विधिश्च प्रक्लिप्तः, विधि प्रक्लिप्तः स्वीकृतः वर्तते। तत्र कथम्? एतदेव ज्ञाप्यति सन्नन्तात् आत्मनेपदं भवति इति ज्ञायते। यदयं शदिमृत्तिभ्यां सन्नन्तात् आत्मनेपदस्य प्रतिषेधं शास्ति। यदा प्रतिषेधं शास्ति तर्हि तत्र विधिरपि करोति, एवम् अस्ति एतस्य स्वरूपम्। चेत् अत्र पुनः अस्तु विध्यर्थः स्वीक्रियते, तर्हि तत् कथं स्यात्? शदिमृत्तिभ्यः इत्यादि सन्नन्ताभ्याम् आत्मनेपदस्य प्राप्तिः स्यात्। तदा उच्यते ननु चोक्तं शदिमृत्तिभ्यां सन्नन्ताभ्याम् आत्मनेपदं प्राप्नोति इति। उच्यते नैष दोषः प्रकृतं सनः न इत्यनुवर्तिष्यते। अर्थात पूर्व सनः इस सूत्रे सनः न इति अनयोः अनुवर्तनं भवति। तदा उच्यते सनः इति अनुवर्तनं कस्मात् सूत्रात् भवति, न इत्यस्य अनुवर्तनं कस्मात् सूत्रात् भवति? भाष्यकारः समाददाति ज्ञाश्रु स्मृदृशां सनः इति सूत्रात् सनः अनुवर्तनं क्रियते, सनः इत्यस्य अनुवर्तनं भविष्यति। अथ च नानोर्ज्ञः इति सूत्रात् सकर्मकात् सनः न भवति इत्युच्यते। प्रत्यङ्भ्यां श्रुवः सनः न, शदे शितः शनः न, मृतेर्लुङ् लुङोः शनः न, एवं रूपेण तत्र विचारः भवति। अर्थात प्रतिपूर्वकात् आङ् पूर्वात् श्रु धातोः सन्नन्तात् अत्र आत्मनेपदस्य नियमो न भवति। एवं शदे शितः इत्यत्रापि सनः न इत्यनुवर्तते, तर्हि तत्र सकर्मकात् तत्र सन्नन्तात् शद धातोः आत्मनेपदस्य नियमनं न भवति। एवं म्रियते लुङ् लिङोः इत्यभिविषये भवति। अत्रापि सनोनः इत्यस्य प्रवृत्तिर्भवति। अतः लुङन्तात् सन्नन्तात् लुङन्तात् लिङन्तात् मृधातोः तत्र न एवं नहीं, तत्र सन्नन्तात् मृधातोः
लुंग लिंग विषये आत्मनेपदं न भवति एवं नियमनं जायते। यह इदानीं पूर्वत्सनः यत् सूत्रं वर्तते तत् किं करोति इति प्रश्नः भवति। एतस्मिन् विषये तत्र भाष्यकारः कथयति यत् पूर्वसनः इति सन इति इत्यनुवर्त्यते, न इति निवृत्तम्, न इत्यस्य अनुवर्तनम् अत्र न भवति। एवं च कृत्वा सोऽपि अदोषो भवति। यदुक्तं निमित्तम् अविशेषितं भवति। अत्र एवं नापि नैव वा पुनरत्र शतम्रियतेभ्यः सन्ते वा आत्मपदं प्राप्नोति। किं कारणं? शदे शितः इत्युच्यते, न च शदिरेव आत्मपदस्य निमित्तं। किं तर्हि शिदपि निमित्तं तत्र वर्तते। अथादि शदिरेव शित् परस्तु निमित्तं। तत्र शतः परे एव शित् यदा भवति तदा तत्र आत्मपदस्य भवति। न चायं सन परः शित् परो भविष्यति। यदा सन भवति तदा सा तत्र शित् परः न भवितुमर्हति। अतः तस्मात् आत्मपदस्य नियमनं न प्राप्नोति। यत्र तर्हि शिन् नाश्रीयते म्रियतेर्लिङ्गोश्च तत्र किं स्यात्? अत्रापि न म्रियते आत्मपदस्य निमित्तम्। अत्र म्रियते इत्यपि आत्मपदस्य निमित्तं न भवति। किं तर्हि लुङ्लुङौ अपि निमित्तं, लुङ्लुङ् विषये निमित्तं वर्तते। अथापि म्रियते लुङ्लिङ् परस्तु निमित्तं न चायं सन परः लुङ्लुङौ परो भवति। अयं सन तत्र न चायं सन परः, यदा अयं सन परः भवति तदा लुङ्लिङ् साक्षात् निमित्तं न भवति। अतः तत् अत्रापि न दोषः। एवं रूपेण अत्र सम्यक्तया प्रतिपादितम्। अत्र पुनः विचारः भवति एतस्मिन् सूत्रे यत् एतत् सूत्रं यद् वर्तते, यतोहि अत्र अतिदेशसूत्रमपि एतद् भवति। पूर्वत्सनः यथा यस्मात् धातोः सनः विधानात् पूर्वं यादृशं स्वरूपम् आत्मनेपदीयं स्वरूपं वर्तते, तादृशीयस्य स्वरूपस्य अतिदेशः सन्नन्तादपि भवति, तेन आत्मनेपदस्य नियमनं जायते। अत्र तादृशस्य विषये विचारः भवति। किं पुनः पूर्वस्य यद् आत्मनेपददर्शनं तत्सन्नन्तस्य अतिदिश्यते इति प्रश्नः। कीदृशः विचारः अत्र प्रवर्तते पूर्वत्सनः इति विषये? किं पुनः पूर्वस्य यत् आत्मनेपददर्शनं सनः पूर्वस्य धातोः यत् आत्मनेपददर्शनं वर्तते तत्सन्नन्तस्यापि तादृशम् अतिदेशः अत्र क्रियते वा? एवं प्रश्नः। एतस्य प्रश्नस्य विषये कैयटः सम्यक्तया एतस्य स्वरूपं प्रस्तौति। किं पुनः किमयं कार्यातिदेशः यथा पूर्वस्मात् आत्मनेपदं विधेः तत्सन्नन्तादपि आयुषित निमित्तातिदेशः। कीदृशः अयम् अतिदेशः वर्तते? कार्यातिदेशो वा निमित्तातिदेशो वा इति मत्वा अयं प्रश्नः वर्तते। तत्र कार्यातिदेशे सति निमित्तातिदेशे सति तस्य स्वरूपं किं स्यात्? पूर्वस्य निमित्तं ङित्वादि तत्सन्नन्तस्य अतिदिश्यते, निमित्ते चातिदिष्टे तत्प्रयुक्तत्वादेव कार्यं भवति। अर्थात् एवं रूपेण प्रश्नः भवति। अत्र भाष्यकारः कथयति एवं भवितुमर्हति। किं भवितुमर्हति? अर्थात् एवं भूतः प्रश्नः भवितुमर्हति। यत् कार्यातिदेशो वा भवतु निमित्तातिदेशो वा भवतु। अत्र पुनः अत्र विषये कश्चन प्रश्नः भवति वार्तिककारस्य। पूर्वस्य आत्मनेपद दर्शनात् सन्नन्तात् आत्मनेपदभावः इति चेत् उपादिषु चेत् गुपादिषु अप्रसिद्धिः इति। अर्थात चेत अत्र कार्यातिदेशः स्वीक्रियते। तो कार्यातिदेशे स्वीकारे पूर्वस्य आत्मनेपद दर्शनात् सन्नन्तात् आत्मनेपदभावः इति चेत गुपादिषु अप्रसिद्ध हुए। पूर्वस्य आत्मनेपद दर्शनात् सन्नन्तात् आत्मनेपदं भवति चेत गुपादिषु गुप्तिभ्यः सन् इत्यादिषु अत्र प्रसिद्धिः स्यात्। कथं? गुपादीनां न प्राप्नोति।
उपाधीनां तत्र अत्र कथं स्यात् यतो हि गुप्तिजितिभ्यः सन् इत्यत्र यः सन् वर्तते सः सन् प्रत्ययः तत्र स्वार्थिकः वर्तते केवलं धातोरर्थमेव प्रस्तौति किमपि भिन्नम् अर्थं न प्रस्तौति कमपि फलतः अत्र पूर्वत्सना इत्यस्य प्राप्तिरेव न स्यात् सनः पूर्वं तस्य आत्मनेपदं वा परस्मैपदम् इत्यस्य किमपि कश्चन विचारः वर्तते कथमत्र स्यात् अतः अत्र उपादिषु तत्र आत्मनेपदस्य वा प्राप्तिरेव न स्यात् जुगुप्सते मीमांसते इत्यादि नहीं एतेभ्यः प्राक् सनः आत्मनेपदं वा आत्मनेपदं नापि परस्मैपदं पश्यामः सनः आत्मनेपदं नापि परस्मैपदं पश्यामः किमपि तत्र स्वरूपं नास्ति अत्र उच्यते नारायण अत्र भाष्यकारः कथयति पूर्वं वार्तिकं सिद्धं तु पूर्वस्य लिंगातिदेशात् अर्थात एतत् सिद्धं वर्तते कथं सिद्धमेतत् पूर्वस्य यत् आत्मनेपदलिंगं तत्सन्नन्तस्य अपि अतिदिश्यते पूर्वस्य यल्लिंगं लिंगं किमस्ति लिंगमस्ति अनुदात्तेत् गीत एवं इत्यादि रूपं तच्चेत् तत्र वर्तते तर्हि सः धातु आत्मनेपदं भवति चेत् तल्लिंगं नास्ति तर्हि परस्मैपदं भवति अर्थात आत्मनेपद नियामकानां लिंगानां स्थितिः यस्मिन् धातुः वर्तते सः धातुः पूर्वम् आत्मनेपदम् आत्मनेपदीयं भवति आत्मनेपदीयः भवति यस्य धातुः तस्मात् लिंगात् हीनः सः धातुः परस्मैपदी भवति एवं तत्र तस्यापि ज्ञानं भवितुमर्हति अतः सिद्धं तु पूर्वस्य लिंगातिदेशात् इत्थम् एतादृशः सम्यक् विचारः अत्र सञ्जातः अग्रेपि अत्र विचारः वर्तते समयाभावात् तस्य विवेचनम् अस्माभिः न क्रियते श्वः एतस्मिन् विषये विचारं कर्ता स्मः अद्य अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।